हरि ओम। संस्कृत भाषा विश्वस्य प्राचीनतमा भाषा अस्ति। इयं भाषा सर्वासां भाषाणां जननी इति मन्यते। नमो नमः। अहम् अस्मि आचार्य दीपकः। अद्य वयं विद्यालयस्य विषये 5 सरलवाक्यानि ज्ञास्यामः। तर्हि आरभामहे। मम विद्यालयः सुन्दरः अस्ति। मम विद्यालयः सुन्दरः अस्ति। अहं प्रतिदिनं विद्यालयं गच्छामि। अहं प्रतिदिनं विद्यालयं गच्छामि। विद्यालये बहवः छात्राः सन्ति। विद्यालये बहवः छात्राः सन्ति। अस्माकं विद्यालये विशालं क्रीडाङ्गणम् अस्ति। अस्माकं विद्यालये विशालं क्रीडाङ्गणम् अस्ति। विद्यालयः ज्ञानस्य मन्दिरम् अस्ति। विद्यालयः ज्ञानस्य मन्दिरम् अस्ति। यदि इदं भवद्भ्यः रोचते तर्हि चलच्चित्रस्य अनुमोदनं कुर्वन्तु, अन्येभ्यः प्रेषयन्तु, तथा च माध्यममार्गम् अपि अनुसरन्तु। पुनर्मिलामः अन्यस्मिन् विषये। धन्यवादः।